आनविभवगन्धाः परगताः सतां येनोद्दिष्टम् विषममसि धाराव्रतमिदं करेष्लाघ्यस्त्यागशिरसि गुरुपादप्रणयिता न शङ्कते रुद्रो जन्तुः परिग्रह फल्गुणर् पशुपति शिरस्तः क्षितिधरं महीध्रादुतुङ्गा दवनिमवनेश्चापि जलधिम् अधोधो गङ्गेयं पदमुपगतास्तोकमथवा विवेकभ्रष्टानां भवति विनिपातः सतमुखः शक्यो प्राणाघातान्निवृत्तिः परधनहरणे संयमः सत्यवाक्यं काले शक्या प्रदानं युवतिजनकथा मूकभावः परेषां तृष्णास्रोतो विभङ्गो गुरुषु च विनयः सर्वभूतानुकम्पा सामान्यः सर्वशास्त्रेष्वनुपहत विधिः श्रेयसामेष पन्थाः स्तोमस्तवन्नन्वयं न स्वादूनि मृदूनि पद्ये कथनकाले सन्धिः अवश्यं करणीयः यत्त्वन्मूलनिषन्न खिन्नपतिकः स्तोमस्तुवन्नन्वयं न स्वादूनि मृदूनि खादति फलान्युत्कण्ठमुत्कण्ठितम् सिंहशुण्डकरीन्द्रकुम्भगलितं रक्ताक्तमुक्ताफलं कान्तारे बदरी धिया द्रुतमगाद्भिल्लस्य पत्नी मुदा पाणिभ्यामपगुह्य शुक्लकठिनं तद्वीक्षदूरे जहावस्थाने पततामतीव महताम् एतादृशी स्याद्गतिः मयि सा विरक्ता सापन्यमिच्छति जनं स जनोऽन्यसक्तः अस्मत्कृते च परिशुष्यति काचिदन्याधिक्तां च तं च मदनं च इमां च मां च अज्ञः सुखमाराध्य सुखतरमाराध्यते विशेष मनरस्य रूपमधिकं प्रच्छन्नगुप्तं धनं विद्या भोगकरी यशः सुखकरी विद्या गुरूणां गुरुः विद्या बन्धुजनो विदेशगमने विद्या परा देवता विद्या राजसु पूजिता न तु धनं विद्याविहीनः पशुः क्षान्तिश्चेत् कवचेन किं किमरिभिः क्रोधोऽस्ति चेत् देहिनां ज्ञातिश्चेदनलेन किं यदि सुहृत् दिव्यौषधैः किं फलं किं सर्पैर्यदि दुर्जनाः किमुधनैर्विद्या न वन्द्या यदि व्रीडा चेत् किमुभूषणैः सुकविता यद्यस्ति राज्येन किं दाक्षिण्यं स्वजने दया परजने शाठ्यं सदा दुर्जने प्रीतिः साधुजने नयो नृपजने विद्वज्जने चार्जवं शौर्यं शत्रुजने क्षमा कुरुजने कान्ताजने धृष्टता ये चैवं पुरुषा कलाशु कुशलास्तेष्वेव लोकस्थितिः दाक्षिण्यं अंतिमं चरणं ये चैवं पुरुषाः कलासु कुशलास्तेष्वेव लोकस्थितिः जाड्यं धियो हरति लाङ्गूलचालनमधश्चरणावपातं भूमौ निपत्यवदरो दरदर्शनं च श्वापिण्डदस्य कुरुते गजपुङ्गवस्तु धीरं विलोकयति चाटुशतैश्च भुङ्क्ते परिवर्तिनि संसारे मृतः को वा न जायते स जातो येन जातेन याति वंशः समुन्नतिं कुसुमस्तबकस्येव द्वैवृत्तिर्मनस्मिनः ऊर्ध्नि वा सर्वलोकस्य विशीर्येत वनेऽथवा
सन्त्यन्येऽपि बृहस्पतिप्रभृतयः सम्भाविताः पञ्चशाः तान् प्रत्येष विशेषविक्रमरुचि राहुर्न वैरायते द्वावेवग्रसते दिवाकरनिशा प्राणेश्वरौ भास्वरौ भ्रातः पर्वणि पश्यदानवपतिः शीर्षावशेषाकृतिः शुष्यति काचिदन्या अस्मत्कृते च परिशुष्यति का अस्मत्कृते च प्रथमं किम् उक्तम्? यां चिन्तयामि सततमैषा अस्मत्कृते च अस्मत्कृते इति इदानीम् उच्यते अस्मात् कृते इति रागेण दोषः क्रियते अस्मत्कृते च परिशुष्यति काचिदन्या शुष्यति अपि अस्ति तुष्यति अपि अस्ति धिक्तां च तं च मदनं च इमां च मां च अज्ञः सुखतरमाराध्यते विशेषज्ञः सुखतरमाराध्यते विशेषज्ञः ज्ञानलवदुर्विदग्धं ब्रह्मापि नरं न रञ्जयति प्रसह्य मणिमुत्थरेन्मकरवक्रदंष्ट्राङ्कुरात् प्रसह्य मणिमुत्थरेन्मकरवक्रदंष्ट्राङ्कुरात् लड़कियों से बहुत समुद्रमपि संतरे प्रचल दुर्मिमालाकुलं लड़कियों से बहुत वो कर रही है। शिरसि पुष्पवद्धारयेन् नत्तु प्रतिनिविष्टमूर्खजनचित्तमाराधयेत् कृतैलमपि यत्नातः पीडयन् पिबेचामिगतृष्णिकासु सलिलं पिपासार्दितः कदाचिदपि पर्यटनशशविषाणमासादयेन् नत्तु प्रतिनिविष्टमूर्खजनचित्तमाराधयेत् व्यालं बालं मृणालतन्तुभिरसो रोद्धुं समुद्रिम्भते तस्य कथासु तैलमपि यत्नन्तः पीडयन् पिबेच्छं मृगतृष्णिकासु सालिलं पिपासार्दितः कदाचिदपि पर्यटन् शशविषाणमासादयन् न तु प्रतिनिर्विष्टमूर्खजनचित्तमाराधयेत् व्यालं बालमृणालतन्तुभिरसो रोद्धुं समुद्रिम्भते चेत्त्वं वज्रमणिं शिरे सकुसुम प्रान्तेन सन्नह्यते माधुर्यं मधुबिन्दूनां रचयितुं क्षाराम्बुधैर्यते नेतुं वाञ्छति यखलान् पतिततां सुप्तसुधाश्चन्दिवे वविदां समाजे विभूषणं मौनम पंडितानां प्राणाघातान्निवृत्तिः परधनहरणे संयमः सत्यवाक्यं काले शक्त्या प्रदानं युवतिजनकथा मूकभावः परेषां तृष्णास्त्रोतो विभङ्गो गुरुषु तृष्णास्त्रोतो तृष्णास्रोतो विभङ्गो गुरुषु च विनयः सर्वभूतानुकम्पा प्रारभ्यते न खलु सामान्यास्तु परार्थमुद्यमभृतः
प्राणाघातान्निवृत्तिः परधनहरणे संयमः सत्यवाक्यं काले शक्त्या प्रदानं युवतिजनकथा मूकभावः परेषां तृष्णास्रोतो विभङ्गो गुरुषु च विनयः सर्वभूतानुकम्पा सामान्यः सर्वशास्त्रेष्वनुपहत विधिः श्रेयसामेष पन्थाः प्रारभ्यते न खलु विघ्नभयेन नीचैः प्रारभ्य विघ्नविः। श्रीप्रिय रामानुजदासी अस्मि। मया एतानि 500-100 सुभाषितानि सम्पूर्णतया कण्ठस्थीकृतानि। एतानि सुभाषितानि भवतां कृपया मया क्रमेण व्युत्क्रमेण मण्डूकप्लुत्या श्लोकद्वयेन मण्डूकप्लुत्या श्लोकत्रयेण मण्डूकप्लुत्या संख्याक्रमेण श्लोकान् छन्दांसि तल्लक्षणानि च वक्तुं समर्थास्मि। तद्विहाय मया यदि भवन्तः मह्यं श्लोकस्य कस्यापि पादं वदन्ति चेत् अहं सम्पूर्णश्लोकमपि वक्तुं प्रयत्नं करिष्यामि। अतः तदनुगुणं मम परीक्षां कुर्वन्तु इत्यहं सविनयं प्रार्थये। दिक्कालाद्यनवच्छिन्नानन्दचिन्मात्रमूर्तये स्वानुभूत्येकमानाय नमः शान्ताय तेजसे यां चिन्तयामि सततं मयि सा विरक्ता साप्यन्यमिच्छति जनं स जनोऽन्यसक्तः अस्मत्कृते च परिशुष्यति काचिदन्या धिक्तां च तं च मदनं च इमां च मां च अज्ञसुखमाराध्यः सुखतरमाराध्यते विशेषज्ञः ज्ञानलवदुर्विदग्धं ब्रह्मापि तं नरं नरञ्जयति प्रसह्यमणिमुद्धरेन्मकरवक्त्रदंष्ट्राङ्कुरात् समुद्रमपि सन्तरेत् प्रचलदूर्मिमालाकुलं भुजङ्गमपि कोपितं शिरसि पुष्पवत्थारयेन्नतो प्रतिनिविष्टमूर्खजन चित्तमाराधयेत्। शास्त्रोपस्कृतशब्दसुन्दरगिरः शिष्यप्रदेयागमा विख्याताः कवयो वसन्ति विषये यस्य प्रभोर्निर्थनाः तज्जाड्यं वसुधाधिपस्य कवयस्त्वर्थं विनापीश्वराः कुत्स्याः स्युः कुपरीक्षकानमणयो यैरर्घतः पातिताः। क्वचित् पृथ्वीशय्यः क्वचिदपि च पर्यङ्कशयनः क्वचित् शाकाहारः क्वचिदपि च शाल्योदनरुचिः क्वचित् पन्थाधारी क्वचिदपि च दिव्याम्बरधरो मनस्वी कार्यार्थी न गणयति दुःखं न च सुखम् ऐश्वर्यस्य विभूषणं सुजनता शौर्यस्य वाक्संयमो ज्ञानस्योपशमश्रुतस्य विनयो वित्तस्य पात्रे व्ययः अक्रोधस्तपसः क्षमा प्रभवितुर्धर्मस्य निर्व्याजता सर्वेषामपि सर्वकारणमिदं शीलं परं भूषणम्। ततः मण्डूकप्लुतिः संख्याद्वयात् परम्। ओके। अलसस्य कुतो विद्या अविद्यस्य कुतो धनम् अधनस्य कुतो मित्रम् अमित्रस्य कुतः सुखम् भग्नाशस्य करण्डपिण्ड आलस्यं हि मनुष्याणां शरीरस्थो महारिपुः नास्त्युद्यमसमो बन्धुः कुर्वाणो नावसीदति भग्नाशस्य करण्डपिण्डिततनोर्म्लानेन्द्रियस्य क्षुधा कृत्वा खुर्विवरं स्वयं निपतितो नक्तं मुखे भोगिनः तृप्तस्तत्पिशितेन सत्वरमसौ तेनैव यातः पथा लोकाः पश्यत दैवमेव हि नृणां वृद्धौ क्षये कारणम्। परिवर्तिनि संसारे मृतः को वा न जायते स जातो येन जातेन याति वंशः समुन्नतिम्। श्लोकद्वयं नास्ति एकं श्लोकम्। परिवर्तिनि संसारे मृतः को वा न जायते स जातो येन जातेन याति वंशः समुन्नतिम्।
स्वल्पस्नायुवसावशेषमलिनं निर्मांसमप्यस्थिकं श्वालब्ध्वा परितोषमेति न तु तत्तस्य क्षुधा शान्तये सिंहो जम्बुकमङ्कमागतमपि त्यक्त्वा निहन्ति द्विपं सर्वः कृच्छ्रगतोऽपि वाञ्छति जनः सत्त्वानुरूपं फलम् असन्तो नाभ्यर्थ्या सुहृदपि न याच्यः कृशधनः प्रियान्याय्या वृत्तिर्मलिनमसुभङ्गेऽप्यसुकरं विपद्युच्चैस्थेयं पदमनुविधेयं च महतां सतां केनोद्दिष्टं विषममसि धारा व्रतमिदम् पञ्चत्रिंशत्पदे मालिनी मालिनी नास्ति मालिनी पञ्चत्रिंशत्पदे वहति भुवनश्रेणं शेषः फणाफलकस्थितां कमठपतिना मध्ये पृष्ठं सदा च धार्यते तमपि कुरु सदा स च धार्यते तमपि कुरुते क्रोडाधीनं पयोधिरनादरात् अहः महतां निस्सीमानः चरित्रविभूतयः हरिणी रसयुगहयैर्सौम्रौ श्लौगो यदा हरिणी तदा कदर्थितस्य कान्ताकटाक्षविशिखानलुनन्ति यस्य चित्तं न निर्दहति कोपकृशानुतापः कर्षन्ति भूरि विषयाश्च न लोभपाशैः सत् लोकत्रयं जयति कृत्स्नमिदं सधीरः उक्तावसन्ततिलकातभजा जगौगः वह्निस्तस्य जलायते जलनिधिः कुल्यायते तत्क्षणात् मेरुस्वल्पशिलायते मृगपतिः सद्यः कुरङ्गायते व्यालो माल्यगुणायते विशरसः पीयूषवर्षायते यस्याङ्गेऽखिललोकवल्लभतमं शीलं समुन्मीलति अतिकुपितापि सुजना योगेन मृदु भवन्ति न तु नीचाः हेम्नः कठिनस्यापि द्रवणोपायोऽस्ति न तृणाना अञ्जलिस्थानि पुष्पाणि वासयन्ति करद्वयम् अहो सुमनसां प्रीतिः वामदक्षिणयोः समा अर्थेन तु विहीनस्य पुरुषस्य अल्पमेधसः क्रियाः सर्वा विनश्यन्ति ग्रीष्मे कुसरितो यथा अर्थनाशं मनस्तापं गृहे दुश्चरितानि च वञ्चनं जापमानं च मतिमान् न प्रकाशयेत् अहं स्वर्णं न मे दुःखम् अग्निदाहेन ताडने एतत्तु मे महादुःखं गुञ्जया तोलयन्ति माम् अहो किमपि चित्राणि चरित्राणि महात्मनां लक्ष्मीस्तृणाय मन्यन्ते तत्फरेण नमन्त्यपि अहो दुर्जनसंसर्गात् मानहानिः पदे पदे पावको लोहसङ्गेन मुद्गरैरभिताड्यते अब्धेः क्षारं जलं पीत्वा गर्जन्ति मधुरं भुविं परोपकारे निरता अब्धेः क्षारं जलं पीत्वा गर्जन्ति मधुरं भुविं वर्षन्ति मधुरं भुविं परोपकारे निरताः कथं मेघा न सज्जनाः अपेक्षन्ते न तस्नेहं न पात्रं न दशान्तरं सदा लोकहिते युक्ता रत्नदीपा इवोत्तमाः अधमाधनमिच्छन्ति धनं मानं च मध्यमाः उत्तमा मानमिच्छन्ति मानो हि महतां धनम् अश्वं सिंहक्षुण्णकरीन्द्रकुम्भगलितं रक्ताक्तमुक्ताफलं कान्तारे बदरीधिया द्रुतमगाद्भिल्लस्य पत्नी मुदा पाणिभ्यामतिगुह्यशुक्लकठिनं तद्वीक्ष्य दूरे जहौ अस्थाने पततामतीव महतामेतादृशी स्याद्गतिः शार्दूलविक्रीडितम् सूर्याश्वैर्यदिमस्सजौ सततगाः शार्दूलविक्रीडितम् किन्तेन हेमगिरि किन्ते नम्रतया किमुन्नततया किन्ते घनच्छायया किन्ते पल्लवलीलया किमनया चाशोकपुष्यश्रिया यत्त्वन्मूलनिषन्नखिन्नपथिकस्तोमस्तु वन्नन्वयं न स्वादूनि मृदूनि खादति फलान्युत्कण्ठमुत्कण्ठितं दूरे मार्गान् निवससि पुनः कण्टकैरावृतोऽसि
छाया शून्यः फलमपि च ते वानरैरप्यभक्षन् निर्गन्धस्त्वं मधुपरहितश्चाल्मले सारशून्यः सेवास्वागं भवति विफला तिष्ठ निःश्वस्य यामः मन्दाक्रान्ता शीते तीते अस्तु न जाने मेघदूतं न पठितवती मेघदूतं लक्षणं मन्दाक्रान्तां बुधिरसनगामोभनौ तौगयुग्मम् अन्यत्रापि अस्ति जलदेशेषः एकमेव जानामि भग्नाशस्य भग्नाशस्य करण्डपिण्डिततनोर्म्लानेन्द्रियस्य क्षुधा कृत्वा खुर्विवरं स्वयं निपतितो नक्तं मुखे भोगिनः तृप्तस्तत्पिषितेन सत्वरमसौ तेनैव यातः पथा लोकाः पश्यत दैवमेव नृणां वृद्धौ क्षये कारणम् हंसाः पद्मवनाशया मधुलिहः सौरभ्यलाभाशया पन्थास्वादुफलाशया बलिभुजोगृद्धाश्च मासाशया दूरादुन्नतपुष्परागनिकरैर्निस्सारमिथ्योन्नतैर्रेरेशाल्मलिपादपप्रतिदिनं केन त्वमावाञ्छितः वहति भुवनश्रेणिं शेषः फण पद्यं जातमस्ति भवत्येव हर्तुर्याति हर्तुर्याति न गोचरं किमपि शं पुष्णाति यत्सर्वदाप्यर्थिभ्यः प्रतिपाद्यमानमनिशं प्राप्नोति वृद्धिं परां कल्पान्तेष्वपि न प्रयाति निधनं विद्याख्यमन्तर्धनं येषां तान् प्रतिमानमुच्छत नृपाः कस्तैः सह स्पर्धते अधिगतपरमार्थान् पण्डितान् मावमंस्थाः तृणमिव लघुलक्ष्मीर्नैव तान् संवृणद्धि अभिनवमदलेखाश्यामगण्डस्थलानां न भवति विसतन्तुर्वारणं वारणानां मालिनी धन्यवादः केवलं पद्यलिखनमस्ति दिक्कालाद्य प्रथमश्लोकः दिक्कालाद्यनवच्छिन्ना नन्तचिन्मात्रमूर्तये स्वानुभूत्येकमानाय नमः शान्ताय तेजसे यां चिन्तयामि सततं मयि सा विरक्ता साप्यन्यमिच्छति जनं सजनोऽन्यसक्तः अस्मत्कृते च परिशुष्यति काचिदन्या धिक्तां च तं च मदनं च इमां च मां च अज्ञः सुखमाराध्यः सुखतरमाराध्यते विशेषज्ञः ज्ञानलवदुर्विदग्धं ब्रह्मापि नरं न रञ्जयति साहित्यसङ्गीतकलाविहीनः साक्षात् पशुः पुच्छविषाणहीनः तृणं न खादन्नपि जीवमानः तद्भाग्येयं परमं पशूनां यदा येषां न विद्या न तपो न दानं ज्ञानं न शीलं न गुणो न धर्मः ते मर्त्यलोके भुवि भारभूताः मनुष्यरूपेण मृगाश्चरन्ति वरं पर्वतदुर्गेषु भ्रान्तं वनचरै प्रसह्य मणिमुद्रेन्मकरवक्त्रदंशट्राङ्कुरात् समुद्रमपि दंशट्राङ्कुरात्
दंष्ट्राङ्कुरात् समुद्रमपि सन्तरेत् प्रचल दुर्मिमालाकुलं भुजङ्गमपि कोपितं शिरसि पुष्पबद्धारय न तु प्रतिनिविष्टमूर्खजन चित्तमाराधयेत् लभेत सिकतासु तैलमपि यत्नतः पीडयन् पिबेच मृगतृष्णिकासु सलीलं पिपासार्दित कदाचिदपि पर्यटनश्मशानमासादयन् न तु प्रति विपुले स्वास्थां वृथा मा कृताः किन्तेन हेमगिरिणा किन्ते उभयत्र आगच्छतः स्थानद्वये अस्ति षष्टितमः एकमस्ति 20-अधिकशततमे क्रमे किन्तेन हेमगिरिणा रजताद्रिणा वा यत्र स्थिता हि तरवस्तरवस्त एव वन्दामहे मलयमेव यदाश्रयेण शाकोटनिम्बकुटजान्यपि चन्दनानि निर्वाणदीपे षष्टितमे क्रमे नास्ति खलु एतत् पद्यं नास्ति खलु किन्तेन हेमगिरिणा अष्टाशीतितमे अशीति एव खाल्यां वैदूर्यमय्यां पतति तिलकणांश्चान्दनैरिन्धनौघैः सौवर्णैर्लाङ्गलाग्रैर्विलिखति वसुधामर्कमूलस्य हेतोः कृत्वा कर्पूरखण्डां धृतिमिह कुरुते गोद्रवाणां समन्तात् प्राप्ये मां कर्मभूमि अनन्तचिन्मात्रमूर्तये सानुभूत्येकमानाय पुनः वदतु दिक्कालाद्यनव तृतीयपादः सानुभूत्येकमानाय नमः शान्ताय तेजसे यां चिन्तयामि सततं मयि सा विरक्ता साप्यन्यमिच्छति जनं स जनोऽन्यसक्तः अस्मत्कृते च परिशुष्यति काचिदन्या धिक्तां च तं च मदनं च इमां च मां च अधिगत परमार्थान् पण्डितान् मावमस्थास्तृणमेव लघुलक्ष्मीर्नैव तान् सनृणद्धि अभिनवमदलेखा श्यामगण्डस्थलानां न भवति विसतन्तुर्वारणं वारणानाम् साप्यन्यमिच्छति जनं स जनोऽन्यसक्तः अस्मत्कृते च परिशुष्यति काचिदन्या धिक्तां च तं च मदनं च इमां च मां च अज्ञः सुखमाराध्यः सुखतरमाराध्यते विशेषज्ञ ज्ञानलवदुर्विदग्धं ब्रह्मापि नरं न रञ्जयति लभेत सिकतासु तैलमपि यत्नतः पीडयन् पिबेच्च मृगतृष्णिकां सुसलिलं पिपासार्दितः कदाचिदपि पर्यटन् शशविषाणमासादयन् न तु प्रतिनिविष्टमूर्खजनचेत्तमाराध न तु आगकारणतः दीर्घः उच्चार्यते न तु प्रतिनिविष्टमूर्ख नास्ति मूर्ख न तु प्रतिनिविष्टमूर्ख न तु प्रतिनिविष्ट न तु प्रतिनिविष्टमूर्त पालनं ब्राह्मणानां दानं भोगः मित्रसंरक्षणं च येषामेते षड्गुणा न प्रवृत्ताः कोऽर्थस्तेषां पार्थिवोपाश्रयेण यद्धात्रा निजभालपट्टलिखितं स्तोकं महाद्वाधनं तत्प्राप्नोति मरुस्थलेऽपि नितरां मेरौ ततो नाधिकं तद्धि
संख्याक्रमेण न जानाति। आरम्भगुर्वीक्षयिणी क्रमेण लब्ध्वी पुरावृत्तिमदी च पश्चात् दिनस्य पूर्वार्धपरार्धभिन्ना चायेव मैत्री खलसज्जनानाम् रे रे चादकसावधान मनसा मित्रक्षणं श्रूयताम् अम्भोदा बहवो वसन्ति गगने सर्वोऽपि नैतादृशा केचित् रे रे चादकसावधान अम्भोदा बहवो वसन्ति गगने सर्वोऽपि नैतादृश सर्वेऽपि नैतादृशा सः भागः उच्यते सर्वेऽपि नैतादृशा अन्तिमं पदं नैतादृशा सर्वे केचित् वृष्टिभिरार्दयन्ति केचित् वृष्टिभिरार्दयन्ति धरणीं गर्जन्ति केचिद्रदा यं यं पश्यसि गर्जन्ति केचित् त्रुदा केचिद् वृथा यं यं पश्यसि तस्य तस्य पुरतो मां ब्रूहि दीनं वचः मां ब्रूहि दीनं वचः अन्यः एव अर्थः आयाति। सत्यानृता च परुषा प्रियवादनी च हिंसा दयालुरपि सत्यानृता च परुषा प्रियवादनी च वादिनी च हिंसा दयालुरपि चार्थपरावदान्य नित्यव्यया प्रचुर नित्यधनागमा च वाराङ्गनेव नृपनीतिरनेकरूपा आज्ञाकीर्तिः पालनं ब्राह्मणानां दानं भोगः मित्रसंरक्षणं च येषामेते षड्गुणाः प्रवृत्ता कोऽर्थस्तेषां पार्थिवोपाश्रयेण